चित्रापुर गुरु परंपरे का, श्री भवानी शंकर देवा का, श्री भुवनेश्वरी माते का, श्री राजराजेश्वरी माते का, श्री दुर्गा परमेश्वरी माते का। नमः पार्वती पतये, हर हर महादेव। सुदयोज्ज्वलदेहकान्त्या वामोरुपीठगतया निजवामहस्त न्यस्तारुणोत्पलयुजा परिरब्धदेहं शुद्धस्फटिकसङ्काशं विद्याप्रदायकं शुद्धं सच्चित्सुखानन्दं शुद्धपूर्णमहं भजे। ॐ मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्युर्विषेलते मानुषीर्या पाहि नो मन्यो तपसा सजोषाः अभिः मन्यो तपसस्तमीयां तपसा युजा विजाहि शत्रून् अमित्रः व्रत्रः दस्युः च विश्वा दसौन्या भरात्वन्नाः विश्वचर्षणिः सहोरिः सह आमानस्मास्मोज प्रतनासुधीः तन्त्वा मन्यो अकृतुर्जेहिराहं स्वातनोर्बलदेया यमेः अयन्ते अस्मि उपमेयर्वान् प्रतीचेनः सहुरे विश्वधायः जुहोमि ते धरुणं मध्वो अग्रमुभा उपांशु प्रथमा पिबामा त्वया मन्यो सरथमारुजन्तो हर्षमाणसो धृषिता मरुत्वः यज्ञेशव आयुधा संशिशाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरेव मन्यो द्विषितः सहस्वसेनानीर्न सहुरे भूतयेधि सहस्वमन्यो अभिमातिमस्मे वृजं प्रणं प्रेहि शत्रून् उग्रन्ते पाजो नन्वारो रुद्रे वशेन सन्नयसरेकजत्वं विजयशकृदिन्द्र इवानमब्रुवोऽस्माकं मन्यो अधिपा भवेह प्रियन्ते नाम सहुरे गृणीमसि विद्वा तमुत्संयत आबभूथ आभूत्या सहजा वज्रसायकसहो बिभर्षभिभूत उत्तारं कृत्वा नो मन्यो सह मेध्येधि महाधनस्य पुरोहूत संसृजे संसृष्टं धनामुभयो समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः भियन्दधानारधायेषु क्षत्रावः पराजितासो अपनिरायन्तां मयासो अन्नामत्यो विपश्य यः प्राणी शृणोत्युक्तम् अमन्तमो मान्त उपाक्षियन्ति श्रुधि श्रोतश्रद्धिमन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिः कृतमानुषेभिः यं कामयेतं तमुग्रं क्रोणोमि तं ब्रह्माणं तं रुधिं तं सोमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे शरवे हन्तवाओ ततो वितिष्ठे भुवनां विश्वोतामुन्यां हर्षमणोपस्पृशामि अहमेव माता इव प्रवान्या बुभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यै तावती महिला संबभूव। ॐ स्वस्ति श्रीमन्महागणपतये नमः। श्री गुरुभ्यो नमः। श्री भवानी शंकराय नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे शुभकार्येषु विघ्नस्तस्य निजायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं। प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। न सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदि सौ भगवान् मङ्गलाय नमो हरिः। ॐ तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते स्मरामि। यत्र योगेश्वरकृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवाणी तिरुमतिर्मम। अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः। ॐ ब्रह्मा सरस्वतीभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ शचीपुरन्दराभ्यां नमः। ॐ मातापितृभ्यां नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। शुभं शोभनमस्तु। वन्देहरं वरदशूलकपालहस्तं साभेद्यमद्रिसुरयोजलदेहकान्त्या वामोरुपीठगतया निजवामहस्ता न्यस्तारुणोत्पलविरामदेहं वराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजे माद्यां भुवनेश्वरीतां। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। शोणाम्भोरुहसंस्थितं त्रिनयनं वन्दे त्रयविग्रहं दानाम्भोजयुगाभयानिलतं हस्ते प्रबालप्रभं केयूराङ्गदहारकङ्कणधरं कर्णोलसत्कुण्डलं लोकोत्पत्तिविनाशपालनकरं वन्दे परिज्ञानाश्रम श्रीगुरुशङ्कर परिज्ञानाश्रम शङ्कर सद्गुरु केशव वामन कृष्ण पाण्डुरङ्ग आनन्द परिज्ञान गुरु सद्यो जात शङ्कराश्रम सद्गुरु वन्दे गुरुपदाद्वन्द्वं वाङ्मनसगोचरं रक्तशुक्लप्रभामिश्रम् अतर्क्यं जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावना सुब्रह्मण्य नमस्ते सुनमः पुरुषपूर्वज। इदं फलमया देव स्थापितं पुरुषस्तव तेन मे सकलावाप्तिर्भवे जन्मनि जन्मनि। स्वामी श्री सद्गुरुनाथ श्री भवानी शंकर श्री भुवनेश्वरी श्री महागणपती तहीची समस्त सर्व स्वाम्यांगेले समाधीचे सानिध्यांतु आम्ही सर्व मठाचे आडळीती मंडल समाजा वतीने तुमगे सानिध्यान कर प्रार्थना कशी म्हळ्यार मठाचे नवरात्रीचे प्रतिवर्षांतु आश्विज शुक्ल प्रतिपदिदानु आरंभ जावन तसले नवरात्री उत्सव आजी आज धरून घटस्थापना इत्यादी कोंगन आरंभ करता ती मठाचे घटू भुवनेश्वरी सानिध्यांतु प्रतिष्ठ करून नित्यपूजा नवरात्री कल्पोक्त पूजा इत्यादी चलता। तहीची कार्ला मठान चलता की विशेष रीतीचे नवरात्री उत्सव इत्यादी थंय सर्व व्यवस्था केल्लो आसा। हांगा यजमानांगेल प्रतिवर्षांतु यजमान तांगेले देवील घट इत्यादिक प्रतिष्ठ करून पूजा इत्यादिक स्वतः यांचे साध्यशील करता ती तहीची मठाचे वतीने हे पुरा चलता। मरबळ्ळी प्रशांत विवेकानंद कुटुंबे वतीने कासरगोड कुटुंबे वतीने सुभाष देवीदास कासरगोड धारेश्वर विक्रम आणि कुटुंबस्थ मोहन पांडुरंग बळवळ्ळी आणि कुटुंबस्थ मिनोती एस मुर्डेश्वर हिची मथुराबाई चंदावरकर आणि कुटुंबस्थ शंकर दत्तात्रय कायकिणी आणि कुटुंबस्थ आनंद आणि दीपक नाडकर्णी कुटुंबे वतीने श्रीकांत दत्तात्रय नालकूर हांगेले कुटुंबे वतीने हिची मायून कुर्वे वत्सगोत्री सर्व कुटुंबस्थांगेल तर्फेने कुलकर्णी कुटुंबे चंगेल तर्फेने हिची पडकोणे कुटुंबे चंगेले वतीने बेलतंगडी कुटुंबे वतीने मुर्डेश्वर कुटुंबे चंगल वतीने तग्गरशे कुटुंबे वतीने रवींद्र राव तग्गरशे आणि कुटुंब बेनगल कुटुंबे वतीच्याने तर ही जी नगरकर वत्सगोत्री हांगेले कुटुंबे वतीने गणेश रामचंद्र सवनाड आणि कुटुंबे चंगल वतीने जितेंद्र गोकर्ण आणि हांगेले कुटुंबेचे बलनाड कुटुंबे वतीने विवेक बेनगल आणि हांगेले कुटुंबे खातीर जावंक न्हू तग्गरशे सीतारत्न आणि प्रभाकर हांगेले कुटुंबेच्याने तग्गरशे सतीश राव जी हांगेले कुटुंबेचे वतीने बैंदूर कुटुंबे वतीने शिवानंद पांडुरंग आणि कुटुंब लीनता गौरशरण तग्गरशे आणि कुटुंबेचे हांगेले वतीने रघुनंदन मंगेश उद्यावर प्रवीण पुरुषोत्तम कडले आणि सर्व कुटुंबेचे हांगेले खातीर जावंक न्हू ಹೊಸಂಗಡಿ ಮಹಾದೇವಿ ಅಮ್ಮ ದೇವಿಲೆ ವತೀನೆ ಅಥವಾ ತಂಗೆಲ ಕುಟುಂಬೆचे हांगेले वतीने प्रदीप इडगुंजी हांगेले कुटुंबे वतीने मूडबिद्री कुटुंबेचे हांगेले वतीने दिवगी कुटुंबेचे हांगेले तर हीची माविन कुर्वे कंशगोत्री कुटुंबेचे हांगेले वतीने उल्पे कुटुंबेचे हांगेले सरब कुटुंबेचे हांगेले वतीने अशोक नालकूर आनी हांगेले कुटुंबे वतीने सुदेश धारेश्वर आनी हरीश बैंदूर आनी तांगेले कुटुंबेचे हांगेले वतीने संदीप कृष्णानंद कोपीकर कंशगोत्री हांगेले कुटुंबेचे हांगेले वतीने अशी हें सर्व घट इत्यादिक तुगेले कुटुंबेचे हांगेले अथवा सेवेचे देवी मंडपांतु प्रतिष्ठा इत्यादि कोंगेनु नित्य पूजा विनियोगादि चलता ती तर हीच मठाचे घटू भुवनेश्वरीले सानिध्यांतु नित्य संबंधित सप्तशती पारायण तर ही मठा वतीने काळिका सहस्रनाम ललिता सहस्रनाम पारायण आणि भवानी सहस्रनाम पारायण हे सर्व तुका सानिध्यांतु आमी सर्व वैदिक इत्यादिक मेण करता ती तर हीची हाजे समस्त श्रेय मुख्य जावन महाकाली रूपाने कलकी कले रीतीचे तोंदरे तापत्रे इत्यादिक अथवा कले रीतीचे संभवनीय कष्ट नष्ट तोंदरे हे सर्व निवारण करून घेवन महालक्ष्मी रूपाने सर्व अष्टैश्वरी इत्यादिक समाजांतु मठांतु इत्यादिक अनुग्रह जावंका महासरस्वती रूपाने बौद्धिक रूपारी सर्व शिक्षण के समाजांतु अथवा उद्योगा विषयांकी अथवा तांकां करत असले व्यवहार इत्यादिक विषयांकी सर्व बौद्धिक प्रेरणा इत्यादिक प्रचोदना दिवन ताजे उत्तरोत्तर अभिवृद्धी जायशी अनुग्रह करका म्हणून प्रार्थना आसा। मठा वतीने अष्टमी दिवसांतु दुर्गा होमू तदनंतर नवमी दिवसांतु चंडिका हवन आणि त्या दिवसू मठाचे आयुध पूजा तर ही दशमी दिवसांतु विशेष रीतीरी शमी पूजा तदनंतर वाहन पूजा आणि परिवार चौडेश्वरील पूजा हे सर्व मठा वतीने चलता। हा समस्त श्रेय परमपूज्य स्वाम्यांक तर ही समाजा सर्वाक प्राप्त जायशी अनुग्रह करका। विशेषतः स्वाम्यांगेले 60 वर्षाचे हे संदर्भांतु प्रति नवमी दिवसांतु विशेष देवील आराधन इत्यादिक चलता आसा। तशीच नवरात्रीन चलत असले विशेष पूजेचे इत्यादिक श्रेय समस्त स्वाम्यांक आणि सर्वस्त आमगेले समाजाच्यांक सर्वांक प्राप्त जावन मठाचे सर्व अभिवृद्धी कार्य इत्यादिक विषयांतु सर्व उत्तरोत्तर बरेपण जायशी अनुग्रह करका म्हणून तुगेले प्रार्थना आसा। शिराली अथवा श्रीवल्ली म्हळ ग्रामाची तुगेले रक्षणेंत आसा। सर्व दिकांतु देवींगेले स्थान इत्यादिक आसून थंय जालें की नवरात्री खंयचे एक उत्सव आसा विजृंभणेन चलता। हाजे देवील पूर्ण कला कटाक्षा प्रमाणाने मुख्य जावन समाजांतु हे गांवांतु जालें की सर्वथराज बरेपण जायशी संपूर्ण कृपा दृष्टी दवरका। राजकीय सामाजिक आर्थिक विषयान जालें की उत्तरोत्तर अभिवृद्धी इत्यादिक जावन स्वाम्यांगेले खंयची एक स्वप्न साकार करून दिवंका म्हण तुगेले प्रार्थना आसा। सर्व विषयांतु सर्वांक आयुरारोग्य सुख शांती समाधान वर्सा वर्सा करतस ही सेवेचे आनी जास्ती अभिवृद्धी जायशी संपूर्ण कृपा दृष्टी दवरून सर्व विषयान बरेपण जायशी अनुग्रह दवरका म्हण तुगेले प्रार्थना आसा। त्या प्रकार चलून ओम श्रोष्ठन्दनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्यः। व्रातपते नमो गणपते नमः प्रमथपते नमस्ते लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। शङ्करं शङ्कराचार्यं केशवं बाधरायणं सूत्रभाष्यकृतं वन्दे भगवन्तौ पुनः पुनः। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणं पदे पदे। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर रक्षस्व परमेश्वर। ॐ द्रापे अन्धसस्पदे दरिद्रनीललोहिता येषां पुरुषाणां येषां पशूनां मृणानो रुद्रोतमोमयस्कृधे चैद्वीराय नमसा विधेमदे। यच्छञ्च योश्च मनुराय जेपिता तदश्याम तव रुद्रप्रणीतौ। अज्ञानतिमिरान्धस्य ज्ञानान्दयशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। शम्भो महादेव विश्वेशां भरवल्लभ शिवशङ्कर शर्वात्मन् नीलकण्ठ नमोऽस्तु ते। मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय महादेवाय ते नमः। पाण्डुरङ्गाश्रमयोगीन्द्र पादपङ्कजषट्पदः कैवल्याश्रम इत्याख्यस्तत्त्वज्ञाननिरूपकः। नमोऽस्तु गुरुवे तस्मै इष्टदेवस्वरूपिणे यस्य वागमृतं हन्ति विषं संसारसागरात्। आनन्दाश्रमशिष्याग्रं स्वानन्दामुदिमज्जितम् आनन्दाश्रमिणं वन्दे परिज्ञानाश्रमं गुरुम्। दिव्यदीतिरधर्मणाः स्वस्ति पूषा सूरो दधातुनः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुमुपाम्ब्रवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः। विश्वे देवानोऽद्या स्वस्तये वैश्वानरो वसुरग्निस्वस्तये देवावन् प्रभव स्वस्तये स्वस्ति नो पुत्रः आत्महसः। ॐ न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वादशुः परेण नाकं निहितं गुहायां बिभ्राजते यद्यदयो विशन्ति। वेदान्तविज्ञानसुनिश्चितार्थ संन्यासयोगाद्यतय शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे। हरं विपापं परमेश्वरं। तदुपासितव्यं यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। म्हणा श्रीमद पांडुरंगाश्रम स्वामी सद्गुरुवर्यांक, आनंदाश्रम स्वामी सद्गुरुवर्यांक, विज्ञानाश्रम स्वामी सद्गुरुवर्यांक, शंकराश्रम स्वामी सद्गुरुवर्यांक, मठाधीशांक।